मन्दस्मितं मधुरभाषिविशालभालं कर्णाबलं विचलकुण्डलशोभिगण्डं कर्णान्तदीर्घनयनं नयनाभिरामम् प्रातर्भजामि रघुनाथकरारविरुन्दम् रक्षोगणाय भयदौ वरदौ निजेभ्यः यद्राजसंसदि विभज्य महेश महेशचापम् सीताकरग्रहणमङ्गलमापसजः प्रातन्नमामि रघुनाथपदारविन्दम् वज्राङ्कुशादिसुभरेखिसुखावहं मे योगीन्द्रमानसमधुरतसेव्यमानौ शा पापहं सपदि गौतमधर्मपत्न्याः प्रातर्वदामि वचसा रघुनाथ नाम सकलं शमलं निहन्ती यत्पार्वती स्वपतिना सह कामा प्रीत्या सहस्रहरिणाम समं जजापा प्रातश्रये श्रुतिनुतां रघुनाथमूर्त्यु नीलाम्बुजोत्पलसिते तररत्ननीला येयां समस्तमुनिभिर्जनमुक्तिहेतुं यः श्लोकपञ्चकमिदं प्रयतः पठेद्धि नित्यं प्रभातसमये पुरुषप्रबुद्धः प्रबुद्धः श्रीरामकिङ्करजनेषु स एव मुख्यो भूत्वा प्रयाति हरिलोकमनन्यलभ्यम् प्रातः स्मरामि रघुनाथमुखारविन्दम् मन्दस्मितं मधुरभाषिविशालभालं कर्णाबलं विचलकुण्डलशोभिगण्डं कर्णान्तदीर्घनयनं नयनाभिरामम् प्रातर्भजामि रघुनाथकरारविरुदम् रक्षोगणाय भयदौ वरदौ निजेभ्यः यद्राजसंसदि विभज्य महेशचापम् सीताकरग्रहणमङ्गलमापसजः प्रातर्नमामि रघुनाथपदारविन्दम् वज्राङ्कुशादिसुभरेखि सुखावहं मे योगीन्द्रमानसमधुरतसेव्यमानौ सा पापहं सपदि गौतमधर्मपत्न्याः रातर्वदामि वचसा रघुनाथनामवाग्दोषहारी सकलं शमलं निहन्ती यत्पार्वती स्वपतिना सह भोक्तु कामा प्रीत्या समं जजापा प्रातश्रये श्रुतिनुतां रघुनाथमूर्त्यु नीलाम्बुजोत्पलसितेतरत्ननीलाम् आमुक्तमुक्तिकविशेषविभूषणाढ्यां येयां समस्तमुनिभिर्जनमुक्ते हेतुं यश्लोकपञ्चकमिदं प्रयतः पठेद्धि नित्यं प्रभातसमये पुरुषप्रबुद्धः प्रबुद्धः श्रीरामकिङ्करजनेषु स एव मुख्यो भूत्वा प्रयाति हरिलोकमनन्यलभ्यम् प्रातः रघुनाथमुखारविन्दम् मन्दस्मितं मधुरभाषिविशालभालं कर्णाबलं विचलकुण्डलशोभिगण्डं कर्णान्तदीर्घनयनं नयनाभिरामम् प्रातर्भजामि रघुनाथकरारविरुदम् रक्षोगणाय भयदौ वरदौ निजेभ्यः यद्राजसंसदि विभज्य महेशचापम् सीताकरग्रहणमङ्गलमापसद्यः प्रातर्नमामि रघुनाथपदारविन्दम् वज्राङ्कुशादिशुभरेखि सुखावहं मे योगीन्द्रमानसमधुरतसेव्यमानौ शा पापहं सपदि गौतमधर्मपत्न्याः प्रातर्वदामि वचसा रघुनाथनामवाग्दोषहारी सकलं शमलं निहन्ती पार्वती स्वपतिना सह कामा प्रीत्या सहस्रहरिणामसमं जजापा प्रातश्रये श्रुतिनुतां रघुनाथमूर्त्यु नीलाम्बुजोत्पलसितेतरत्ननीलाम् आमुक्तमुक्तिकविशेषविभूषणाढ्यां ज्येयां समस्तमुनिभिर्जनमुक्तिहेतुं यः श्लोकपञ्चकमिदं प्रयतः पठेद्धि नित्यं प्रभातसमये पुरुषः प्रबुद्धः श्रीरामकिङ्करजनेषु स एव मुख्यो भूत्वा प्रयाति हरिलोकमनन्यलभ्यम् प्रातः स्मरामि रघुनाथमुखारविन्दम् मन्दस्मितं मधुरभाषिविशालभालं कर्णाबलं विचलकुण्डलशोभिगण्डं कर्णान्तदीर्घनयनं नयनाभिरामम् प्रातर्भजामि रघुनाथकरारविन्दम् रक्षो गणाय भयदौ वरदौ निजेभ्यः यद्राजसंसदि विभज्य महेश महेशचापम् सीताकरग्रहणमङ्गलमापसद्यः प्रातर्नमामि रघुनाथपदारविन्दम् वज्राङ्कुशादिसुभरेखि सुखावहं मे योगीन्द्रमानसमधुरतसेव्यमानौ शा पापहं सपदि गौतमधर्मपत्न्याः प्रातर्वदामि वचसा रघुनाथनामवाग्दोषहारी सकलं शमलं निहन्ती यत्पार्वती स्वपतिना सह कामा प्रीत्या समं जजापा प्रातश्रये श्रुतिनुतां रघुनाथमूर्त्यु नीलाम्बुजोत्पलसिते तररत्ननीला ज्येयां समस्तमुनिभिर्जनमुक्तिहेतुं यः श्लोकपञ्चकमिदं प्रयतः पठेद्धि नित्यं प्रभातसमये पुरुषः प्रबुद्धः श्रीरामकिङ्करजनेषु स एव मुख्यो भूत्वा प्रयाति हरिलोकमनन्यलभ्यम् प्रातः स्मरामि रघुनाथमुखारविन्दम् मन्दस्मितं मधुरभाषिविशालभालं विशालभालं। विचलकुण्डलशोभिगण्डं कर्णान्तदीर्घनयनं नयनाभिरामम् प्रातर्भजामि रघुनाथकरारविन्दम् रक्षोगणाय भयदौ वरदौ निजेभ्यः यद्राजसंसदि विभज्य महेशचापम् सीताकरग्रहणमङ्गलमापसज्यः प्रातर्नमामि रघुनाथपदारविन्दम् वज्राङ्कुशादिसुभरेखि सुखावहं मे योगीन्द्रमानसमधुरतसेव्यमानौ शा पापहं सपदि गौतमधर्मपत्न्याः रातर्वदामि वचसा रघुनाथनामवाग्दोषहारी सकलं शमलं निहन्ती यत्पार्वती स्वपतिना सह कामा प्रीत्या समं जजापा प्रातश्रये श्रुतिनुतां रघुनाथमूर्त्यु नीलाम्बुजोत्पलसिते तररत्ननीला ज्येयां समस्तमुनिभिर्जनमुक्तिहेतुं यः श्लोकपञ्चकमिदं प्रयतः पठेद्धि नित्यं प्रभातसमये पुरुषः प्रबुद्धः श्रीरामकिङ्करजनेषु स एव मुख्यो भूत्वा प्रयाति हरिलोकमनन्यलभ्यम् प्रातः रघुनाथमुखारविन्दम् मन्दस्मितं मधुरभाषिविशालभालं कर्णाबलं विचलकुण्डलशोभिगण्डं कर्णान्तदीर्घनयनं नयनाभिरामम् प्रातर्भजामि रघुनाथकरारविन्दम् रक्षोगणाय भयदौ वरदौ निजेभ्यः यद्राजसंसदि विभज्य महेशचापम् सीताकरग्रहणमङ्गलमापसज्यः प्रातर्नमामि रघुनाथपदारविन्दम् वज्राङ्कुशादिसुभरेखि सुखावहं मे योगीन्द्रमानसमधुव्रतसेव्यमानौ शा पापहं सपदि गौतमधर्मपत्न्याः रातर्वदामि वचसा रघुनाथनामवाग्दोषहारी सकलं शमलं निहन्ती यत्पार्वती स्वपतिना सह कामा प्रीत्या समं जजापा प्रातस्रये श्रुतिनुतां रघुनाथमूर्त्यु नीलाम्बुजोत्पलसिते तररत्ननीला ज्येयां समस्तमुनिभिर्जनमुक्तिहेतुं यः यश्लोकपञ्चकमिदं प्रयतः पठेद्धि नित्यं प्रभातसमये पुरुषः प्रबुद्धः श्रीरामकिङ्करजनेषु स एव मुख्यो भूत्वा प्रयाति हरिलोकमनन्यलभ्यम् प्रातः स्मरामि रघुनाथमुखारविन्दम् मन्दस्मितं मधुरभाषि विशालभालं। कर्णाबलं विचलकुण्डलशोभिगण्डं कर्णान्तदीर्घनयनं नयनाभिरामम् प्रातर्भजामि रघुनाथकरारवि रक्षो भयदौ वरदौ निजेभ्यः यद्राजसंसदि विभज्य महेशचापम् सीताकरग्रहणमङ्गलमापसद्यः प्रातर्नमामि रघुनाथपदारविन्दम् वज्राङ्कुशादिसुभरेखि सुखावहं मे योगीन्द्रमानसमधुव्रतसेव्यमानौ शा पापहं सपदि गौतमधर्मपत्न्याः प्रातर्वदामि वचसा रघुनाथनामवाग्दोषहारी सकलं शमलं निहन्ती यत्पार्वती स्वपतिना सह भोक्तु कामा प्रीत्या सहस्रहरिणामसमं जजापा प्रातश्रये श्रुतिनुतां रघुनाथमूर्त्यु नीलाम्बुजोत्पलसितेतररत्ननीलाम् आमुक्तमौक्तिकविशेषविभूषणाढ्यां येयां समस्तमुनिभिर्जनमुक्तिहेतुं यश्श्लोकपञ्चकमिदं प्रयतः पठेद्धि नित्यं प्रभातसमये पुरुषः प्रबुद्धः श्रीरामकिङ्करजनेषु स एव मुख्यो भूत्वा प्रयाति हरिलोकमनन्यलभ्यम् इति श्रीरामप्रातः स्मरणम्